श्रीरामसहस्रनामस्तोत्रम्। श्रीगणेशाय नमः। ॐ रामः श्रीमान् महाविष्णुर्जिष्णुर्देवहितावहः तत्त्वात्मा तारकब्रह्म शाश्वतः सर्वसिद्धिदः। राजीवलोचनः श्रीमान् श्रीरामो रघुपुङ्गवः। रामभद्रः सदाचारो राजेन्द्रो जानकीपतिः। अग्रगण्यो वरेण्यश्च वरदः परमेश्वरः। जनार्दनो जितामित्रः परार्थैकप्रयोजनः। विश्वामित्रप्रियो दाता शत्रुजिच्छत्रुतापनः। सर्वज्ञः सर्ववेदादिः शरण्यो वालिमर्दनः। ज्ञानभव्यो परिच्छेद्यो वाग्मी सत्यव्रतः शुचिः। ज्ञानगम्यो दृढप्रज्ञः खरध्वंसः प्रतापवान्। द्युतिमानात्मवान् वीरो जितक्रोधोरिमर्दनः। विश्वरूपो विशालाक्षः प्रभुः परिवृढो दृढः। ईशः खड्गधरः श्रीमान् कौसल्येयो नसूयकः। विपुलांशो महोरस्कः परमेशीपरायणः। सत्यव्रतः सत्यसन्धो गुरुः परमधार्मिकः। लोकेशो लोकवन्द्यश्च लोकात्मा लोककृद्विभुः। अनादिर्भगवान् सेव्यो जितमायो रघोद्वहः। रामो दयाकरो दक्षः सर्वज्ञः सर्वपावनः। ब्रह्मण्यो नीतिमान् गोप्ता सर्वदेवमयो हरिः। सुन्दरः पीतवासाश्च सूत्रकारः पुरातनः। सौम्यो महर्षिः कोदण्डः सर्वज्ञः सर्वकोविदः। कविः सुग्रीववरदः सर्वपुण्याधिकप्रदः। भव्योजितारिषड्वर्गो महोदारो घनासनः। सुकीर्तिरादिपुरुषः कान्तः पुण्यकृतागमः। अकल्मषश्चतुर्बाहुः सर्वावासो दुरासदः। स्मितभाषी निवृत्तात्मा स्मृतिवान् वीर्यवान् प्रभुः। धीरो दान्तो घनश्यामः सर्वायुधविशारदः। अध्यात्मयोगनिलयः सुमनाः लक्ष्मणाग्रजः। सर्वतीर्थमयः शूरः सर्वयज्ञफलप्रदः। यज्ञस्वरूपो यज्ञेशो जरामरणवर्जितः। वर्णाश्रमगुरुर्वर्णी शत्रुजित्पुरुषोत्तमः। शिवलिङ्गप्रतिष्ठाता परमात्मा परापरः। प्रमाणभूतो दुर्गेयः पूर्णः परपुरञ्जयः। अनन्तदृष्टिरानन्दो धनुर्वेदो धनुर्धरः। गुणाकारो गुणश्रेष्ठः सच्चिदानन्दविग्रहः। अभिवाद्यो महाकायो विश्वकर्मा विशारदः। विनीतात्मा वीतरागस्तपस्वी सोजनेश्वरः। कल्याणः प्रभवति कल्पः सर्वेशः सर्वकामदः। अक्षयः पुरुषः साक्षी केशवः पुरुषोत्तमः। लोकाध्यक्षो महाकार्यो विभीषणवरप्रदः। आनन्दविग्रहो ज्योतिर्हनुमत्प्रभुरव्ययः। भ्राजिष्णुः सहनो भोक्ता सत्यवादी बहुश्रुतः। सुखदः कारणं कर्ता भवबन्धविमोचनः। देवचूडामणिर्नेता ब्रह्मण्यो ब्रह्मवर्धनः। संसारतारको रामः सर्वदुःखविमोक्षकृत्। विद्वत्तमो विश्वकर्ता विश्वकृद् च। नित्यो नियतकल्याणः सीताशोकविनाशकृत्। काकुतस्थः पुण्डरीकाक्षो विश्वामित्रभयापहः। मारीचमथनो रामो विराधवधपण्डितः। दुःस्वप्ननाशनो रम्यः किरीटी त्रिदशाधिपः। महाधनुर्महाकायो भीमो भीमपराक्रमः। तत्त्वस्वरूपस्तत्त्वगस्तत्त्ववादी सुविक्रमः। भूतात्मा भूतकृत्स्वामी कालज्ञानी महावपुः। अनिर्विण्डो गुणग्रामो निष्कलङ्कः कलङ्कः। स्वभावभद्रः शत्रुघ्नः केशवः स्थाणुरीश्वरः। भूताधिशम्भुरादित्यः स्थविष्टः शाश्वतो ध्रुवः। कवची कुण्डली चक्री खड्गी भक्तजनप्रियः। अमृत्युर्जन्मरहितः सर्वजित् सर्वगोचरः। अनुत्तमो प्रमेयात्मा सर्वात्मा गुणसागरः। रामः समात्मा समगो जटामुकुटमण्डितः। अजेयः सर्वभूतात्मा विश्वक्षेनो महातपः। लोकाध्यक्षो महाबाहुरमृतो वेदवित्तमः। सहिष्णुः सद्गतिः शास्ता विश्वयोनिर्महाद्युतिः। अतीन्द्र ऊर्जितः प्रांशुरूपेन्द्रो वामनो बलिः। धनुर्वेदो विधाता च ब्रह्मा विष्णुश्च शङ्करः।
हंसो मरीचिर्गोविन्दो रत्नगर्भो महद्युतिः व्यासो वाचस्पतिः सर्वदर्पितासुरमर्दनः जानकीवल्लभः श्रीमान् प्रकटः प्रीतिवर्धनः सम्भवोतीन्द्रियो वेद्यो निर्देशो जाम्बवत्प्रभुः मदनो मन्मथो व्यापी विश्वरूपो निरञ्जनः नारायणोऽग्रणी साधुर्जटायु प्रीतिवर्धनः नैकरूपो जगन्नाथः सुरकार्यहितः प्रभुः जितक्रोधो जिताराधिप्लवगाधिपराज्यदः वसुधा सुभजो नैकमायो भव्यप्रमोदनः चण्डांशु सिद्धिदः कल्पः शरणागतवत्सलः अगदो रोगहर्ता च मन्त्रज्ञो मन्त्रभावनः सौमित्रिवत्सलो धुर्यो व्यक्ताव्यक्तस्वरूपधृक् वसिष्ठो ग्रामणीः श्रीमान्नकुलः प्रियंवदः अतुलः सात्विको धीरः सरासनविशारदः ज्येष्ठः सर्वगुणोपेतः शक्तिमास्ताटकान्तकः वैकुण्ठः प्राणिनां प्राणः कमलः कमलाधिपः गोवर्धनधरो मत्स्यरूपः कारुण्यसागरः कुम्भकर्णप्रभेत्ता च गोपीगोपालसंवृतः मायावी व्यापको व्यापी रेणुकेयबलापहः पिनाकमथनो वन्द्यः समर्थो गरुडध्वजः लोकत्रयाश्रयो लोकाभरितो भरताग्रजः श्रीधरः संगतिर्लोकसाक्षी नारायणो विभुः मनोरूपी मनोवेगी पूर्णः पुरुषपुङ्गवः यदुश्रेष्ठो यदुपतिर्भूतावासः सुविक्रमः तेजोधरो धराधरश्चतुर्मूर्तिर्महानिधिः चाणूरमथनो वन्द्यः शान्तो भरतवन्दितः शब्दातिगो गभीरात्मा कोमलाङ्गः प्रजागरः लोकोर्ध्वगः शेषसायी क्षीराब्धिनिलयो मलः आत्मज्योतिरदीनात्मा सहस्रार्चिः सहस्रपात् अमृतांशुर्महीगर्तो निवृत्तविषयस्पृहः त्रिकालज्ञो मुनिः साक्षी विहाय सगतिः कृति पर्जन्यः कुमुदो भूतावासः कमललोचनः श्रीवत्सवक्षाः श्रीवासो वीरः लक्ष्मणाग्रजः लोकाभिरामो लोकारिमर्दनः सेवकप्रियः सनातनतमो मेघश्यामलो राक्षसान्तकः दिव्यायुधधरः श्रीमानप्रमेयो जितेन्द्रियः भूदेववन्द्यो जनकप्रियकृत्प्रपितामहः उत्तमः सात्विकः सत्यः सत्यसन्धस्त्रिविक्रमः सुवृत्तः सुगमः सूक्ष्मः सुघोषः सुखदः सुहृत् दामोदरोच्युतः सारङ्गी वामनो मथुराधिपः देवकीनन्दनः शौरिः शूरः कैटभमर्दनः सप्ततालप्रभेत्ता च मित्रवंशप्रवर्धनः कालस्वरूपी कालात्मा कालः कल्याणदः कलिः संवत्सरो ऋतुः पक्षो हैनं दिवसो युगः स्तव्यो विविक्तो निर्लेपः सर्वव्यापी निराकुलः अनादिनिधनः सर्वलोकपूज्यो निरामयः रसो रसज्ञः सारज्ञो लोकसारो रसात्मकः सर्वदुःखादिगो विद्याराशिः परमगोचरः शेषो विशेषो विगतकल्मषो रघुपुङ्गवः वर्णश्रेष्ठो वर्णभाव्यो वर्णो वर्णगुणोज्ज्वलः कर्मसाक्षी गुणश्रेष्ठो देवः सुरवरप्रदः देवाधिदेवो देवर्षिर्देवासुरनमस्कृतः सर्वदेवमयश्चक्रीसारङ्गपाणी रघुत्तमः मनोगुप्तिरहङ्कारः प्रकृतिः पुरुषोऽव्ययः न्यायो न्यायी नयी श्रीमान्नयो नगधरो ध्रुवः लक्ष्मी विश्वम्भरो भर्ता देवेन्द्रो बलिमर्दनः बाणारिमर्दनो यज्वानुत्तमो मुनिसेवितः देवाग्राणिः शिवध्यान तत्परः परमः परः श्यामगेयः प्रियः शूरः पूर्णकीर्तिः सुलोचनः अव्यक्तलक्षणो व्यक्तो दशास्यद्विपकेशरी कलानिधिः कलानाथः कमलानन्दवर्धनः पुण्यः पुण्याधिकः पूर्णः पूर्वः पूरयिता रविः जटिलः कल्मषध्वान्तः प्रभञ्जनविभावशुः जयजितारिः सर्वादिः शमनो भवभञ्जनः अलङ्करिष्णुरचलो रोचिष्णुर्विक्रमोत्तमः आशुः शब्दपतिः शब्दगोचरो रञ्जनो लघुः निःशब्दपुरुषो मायो स्थूलः सूक्ष्मो विलक्षणः आत्मयोनिरयोनिश्च सप्तजिह्वः सहस्रपात्
सनातनतमः स्रग्वीपेशलो विजिताम्बरः शक्तिमान् शङ्खभृन्नाथो गदाधररथाङ्गभृत् निरीहो निर्विकल्पश्च चिद्रूपो वीतसाध्वसः सनातनः सहस्राक्षः शतमूर्तिर्घनप्रभः हृत्पुण्डरीकशयनः कठिनो द्रव एव च सूर्यो ग्रहपतिः श्रीमान् समर्थो नर्थनाशनः अधर्मशत्रुरक्षोघ्नः पुरुहूतः पुरस्तुतः ब्रह्मगर्भो बृहद्गर्भो धर्मधेनुर्धनागमः हिरण्यगर्भो ज्योतिष्मान् सुललाटः सुविक्रमः शिवपूजारतः श्रीमान् भवानी प्रियकृद्वसी नरो नारायणः श्यामः कपर्दी नीललोहितः रुद्रः पशुपतिः स्थाणुर्विश्वामित्रो द्विजेश्वरः मातामहो मातरिस्वा विरञ्चिर्विष्टरस्रवाः अक्षोभ्यः सर्वभूतानां चण्डः सत्यपराक्रमः बालखिल्यो महाकल्पः कल्पवृक्षः कलाधरः निदाघस्तपनो मेघः शुक्रः परबलापहृत् वसुस्रवाः कव्यवाहः प्रतप्तो विश्वभोजनः रामो नीलोत्पलश्यामो ज्ञानस्कन्दो महाद्युतिः कबन्धमथनो दिव्यः कम्बुग्रीवः शिवप्रियः सुखी नीलः सुनिष्पन्नः सुलभः शिशिरात्मकः असंसृष्टो तिथिसूरः प्रमाथी पापनाशकृत् पवित्रपादः पापारिर्मणिपूरो नभो गतिः उत्तारणो दुष्कृतिः दुर्धर्षो दुःसहो बलः अमृतेशोऽमृतवपुर्धर्मी धर्मः कृपाकरः भगो विवस्वानादित्यो योगाचार्यो दिवस्पतिः उदारकीर्तिरुद्योगी वाङ्मयः सदसन्मयः नक्षत्रमानी नाकेश स्वाधिष्ठान् षडाश्रयः चतुर्वर्गफलं वर्णशक्तित्रयफलं निधिः निधानगर्भो निर्व्याजो निरीशो व्यालमर्दनः श्रीवल्लभः शिवारम्भः शान्तो भद्रः समञ्जयः भूषायी भूतकृद्भूतिर्भूषणो भूतभावनः अकायो भक्तकायस्थः कालज्ञानी महापटुः परार्धवृत्तिरचलो विविक्तः श्रुतिसागरः स्वभावभद्रो मध्यस्थः संसारभयनाशनः वेद्यो वैद्यो वियद्गोप्ता सर्वामरमुनीश्वरः सुरेन्द्रः कारणं कर्म करः कर्मी ह्यधोक्षजः धैर्योग्रधुर्यो धात्री सह संकल्पः सर्वरीपतिः परमार्थगुरुर्दृष्टिः शुचिराश्रितवत्सलः विष्णुर्जिष्णुर्विभुर्यज्ञो यज्ञेशो यज्ञपालकः प्रभुर्विष्णुर्ग्रसिष्णुश्च लोकात्मा लोकपालकः केशवः केशिहा काव्यः कविः कारणकारणं कालकर्ता कालशेषो वासुदेवः पुरुष्टुतः आदिकर्ता वराहश्च वामनो मधुसूदनः नारायणो नरो हंसो विश्वक्सेनो जनार्दनः विश्वकर्ता महायज्ञो ज्योतिष्मान् पुरुषोत्तमः वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः नारसिंहो महाभीमो वज्रदंष्ट्रो नखायुधः आदिदेवो जगत्कर्ता योगीशो गरुडध्वजः गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः पद्मनाभो हृषीकेशो धाता दामोदरः प्रभुः त्रिविक्रमस्त्रिलोकेशो ब्रह्मेशः प्रीतिवर्धनः सन्न्यासी शास्त्रतत्त्वज्ञो मन्दिरो गिरिशो नतः वामनो दुष्टदमनो गोविन्दो गोपवल्लभः भक्तप्रियोच्युतः सत्यः सत्कीर्तिर्धृतिः स्मृतिः कारुण्यः करुणो व्यासः पापः शान्तिवर्धनः बदरीनिलयः शान्तस्तपस्वी वैद्युतः प्रभुः भूतावासो महावासो श्रीनिवासः श्रियः पतिः तपोवासो मुदावासः सत्यवासः सनातनः पुरुषः पुष्करः पुण्यः पुष्कराक्षो महेश्वरः पूर्णमूर्तिः पुराणज्ञः पुण्यदः प्रीतिवर्धनः पूर्णरूपः कालचक्रप्रवर्तनसमाहितः नारायणः परं ज्योतिः परमात्मा सदाशिवः शङ्खे चक्री गदी सारंगी लाङ्गली मुसली हली किरीटी कुण्डली हारी मेखली कवची ध्वजी योद्धा जेता महावीर्यः शत्रुघ्नः शत्रुतापनः शास्ता शास्त्रकरः शास्त्रं शङ्करः शङ्करस्तुतः सारथी सात्विकः स्वामी सामवेदप्रियः समः पवनः संहितः शक्तिः सम्पूर्णाङ्गः समृद्धिमान् स्वर्गदः कामदः श्रीदः कीर्तिदः कीर्तिदायकः
मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकेतनः सर्वात्मा सर्वलोकेशः प्रेरकः पापनाशनः वैकुण्ठः पुण्डरीकाक्षः सर्वदेव नमस्कृतः सर्वव्यापी जगन्नाथः सर्वलोकमहेश्वरः सर्गस्थित्यन्तकृद्देवः सर्वलोकसुखावहः अक्षयः शाश्वतोऽनन्तः क्षयवृद्धिविवर्जितः निर्लेपो निर्गुणः सूक्ष्मो निर्विकारो निरञ्जनः सर्वोपाधिविनिर्मुक्तः सत्तामात्रव्यवस्थितः अधिकारी विभुर्नित्यः परमात्मा सनातनः अचलो निश्चलो व्यापी नित्यतृप्तो निराश्रयः श्यामी युवा लोहिताक्षो दीप्त्या शोभितभाषणः आजानुबाहुः सुमुखः सिंहस्कन्धो महाभुजः सत्त्ववान् गुणसम्पन्नो दीप्यमानः स्वतेजसा कालात्मा भगवान् कालः कालचक्रप्रवर्तकः नारायणः परञ्ज्योतिः परमात्मा सनातनः विश्वकृद्विश्वभोक्ता च विश्वगोप्ता च शाश्वतः विश्वेश्वरो विश्वमूर्तिर्विश्वात्मा विश्वभावनः सर्वभूतसुहृच्छान्तः सर्वभूतानुकम्पनः सर्वेश्वरः सर्वसर्वः सर्वदाश्रितवत्सलः सर्वगः सर्वभूतेशः सर्वभूताशयस्थितः अभ्यन्तरस्थस्तमसश्चेत्ता नारायणः परः अनादिनिधनः स्रष्टा प्रजापतिपतिर्हरिः नरसिंहो हृषीकेशः सर्वात्मा सर्वदृग्वशी जगतस्तस्थुखश्चैव प्रभुर्नेता सनातनः कर्ता धाता विधाता च सर्वेषां पतिरीश्वरः सहस्रमूर्धा विश्वात्मा विष्णुर्विश्वदृग्व्ययः पुराणपुरुषः श्रेष्ठः सहस्राक्षः सहस्रपात् तत्त्वं नारायणो विष्णुर्वासुदेवः सनातनः परमात्मा परब्रह्म सच्चिदानन्दविग्रहः परं ज्योतिः परं धाम पराकाशः परात्परः अच्युतः पुरुषः कृष्णः शाश्वतः शिव ईश्वरः नित्यः सर्वगतः स्थाणु रुद्रः साक्षी प्रजापतिः हिरण्यगर्भः सविता लोककृल्लोकविग्भुः ओङ्कारवाच्यो भगवान् श्रीभूलीलापतिः प्रभुः सर्वलोकेश्वरः श्रीमान् सर्वज्ञः सर्वतोमुखः स्वामी सुशीलः सुलभः सर्वगः सर्वशक्तिमान् नित्यः सम्पूर्णकामश्च नैसर्गिकसुहृत्सुखी कृपापीयूषजलधिः शरण्यः सर्वशक्तिमान् श्रीमान्नारायणः स्वामी जगतां प्रभुरीश्वरः मत्स्यः कूर्मो वराहश्च नारसिंहोऽथ वामनः रामो रामश्च कृष्णश्च बौद्धः कल्की परात्परः अयोध्येशो नृपश्रेष्ठः कुशबालः परन्तपः लवबालः कञ्जनेत्रः कञ्जाघ्रिः पङ्कजाननः सीताकान्तः सौम्यरूपः शिशुजीवनतत्परः सेतुकिच्चित्रकूटस्थः शबरीसंस्तुतः प्रभुः योगिधेयः शिवद्धेयः शास्ता रावणदर्पः श्रीसहस्रण्यो भूतानां संश्रिताभीष्टदायकः अनन्तः श्रीपतिरामो गुणभिर्निर्गुणो महान् एवमादीनि नामानि ह्यसङ्ख्यान्यपराणि च एकैकं नाम रामस्य सर्वपापप्रणाशनं सहस्रनामफलदं सर्वैश्वर्यप्रदायकं सर्वसिद्धिकरं पुण्यं भुक्तिमुक्तिफलप्रदं मन्त्रात्मकमिदं सर्वं व्याख्यातं सर्वमङ्गलम् उक्तानि तव पुत्रेण विघ्नराजेन धीमता सनत्कुमाराय पुरा तान्युक्तानि मया तव यः पठेत् शृणुयाद्वापि स तु ब्रह्मपदं लभेत् तावदेव बलं तेषां महापातकदन्तिनां यावन्न श्रूयते राम नाम पञ्चाननध्वनिः ब्रह्मघ्नश्च सुरापश्च स्तेयी च गुरुतल्पगः शरणागतघाती च मित्रविश्वासघातकः मातृहा पितृहा चैव भ्रूणः वीरः तथा कोटिकोटिसहस्राणि ह्युपपापानि यान्यपि संवत्सरं कृमाज्जप्त्वा प्रत्यहं रामसन्निधौ निष्कण्टकं सुखं भुक्त्वा ततो मोक्षमवापुनुयात् श्रीरामनाम्नां परमं सहस्रकं पापापहं सौख्यविवृद्धिकारकं भवापहं भक्तजनैकपालकं स्त्रीपुत्रपौत्रप्रदमृद्धिदायकं स्त्रीपुत्रपौत्रप्रदमृद्धिदायकं
श्री राम सहस्रनाम स्तोत्रम संपूर्णम। आज रामनवमी के दिन आप भगवान श्री राम जी का यह सहस्रनाम स्तोत्र श्रवण करने से सभी प्रकार के संकट पाप ताप दूर होते। आप पाठ श्रवण करें और चैनल में नए हैं तो चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय श्री राम।